नमो भगवते वासुदेवाय। श्रीमद्भागवत महात्म्यं। कृष्णं नारायणं वन्दे, कृष्णं वन्दे व्रजप्रियं, कृष्णं द्वैपायनं वन्दे, कृष्णं वन्दे प्रथासुतम्। अथ प्रथमोऽध्यायः। सच्चिदानन्दरूपाय विश्वोत्पत्त्यादिहेतवे तापत्रयविनाशाय श्रीकृष्णाय वयं नमः। यं प्रव्रजन्तमनुपेतमपेतकृत्यं द्वैपायनो बृहकातर आजुहावा पुत्रेति तन्मयतया तरवोऽभिनेदुस्तं सर्वभूतहृदयं मुनिमानतोऽस्मि। नैमिषे सूतमासीनं विवाद्या महामतिं कथामृतरसास्वादा कुशला शौनको ब्रवीत्। शौनक उवाच। अज्ञानध्वान्तविध्वंसकोटिसूर्यसमप्रभा सूताख्या हि कथासारं मम कर्णरसायनं। भक्तिज्ञानविरागाप्तो विवेको वर्धते महान् मायामोहनरासश्च वैष्णवैः क्रियते कथं। यः घोरे कलौ प्रायो जीवश्चासुरतां गतः क्लेशाक्रान्तस्य तस्यैव शोधने किं परायणम्। श्रेयसां यद् भवेत् श्रेयः पावनानां च पावनं कृष्णप्राप्तिकरं शश्वत्साधनं तद्वधाधुना। चिन्तामणिलोकसुखं शरद्रु स्वर्गसम्पदं प्रयच्छति गुरुप्रीतो वैकुण्ठं योगिदुर्लभं। सूत उवाच। प्रीति शौनकचित्ते ते रतो वचीं विचार्य च सर्वसिद्धान्तनिष्पन्नं संसारभयनाशनं। भक्त्योगवर्धनं यच्च कृष्णसन्तोषहेतुकं तदहं ते विधास्यामि सावधानतया शृणु। कालव्यालमुखाग्रासा त्रासनरणासहेतवे श्रीमद्भागवतं शास्त्रं कलौकीरेण भासितम्। एतस्मात् परं किञ्चन मनाशुद्धै न विद्यते जन्मान्तरे भवेत् पुण्यं तदा भागवतं लभेत्। पारीक्षिते कथं वक्तुं सभायां संस्थिते सुखे सुधा कुम्भं गृहीत्वैव देवास्तत्र समागमन्। सुखं नत्वा वदन् सर्वे स्वाकार्यकुशलासुराः कथं सुधां प्रयच्छस्व गृहीत्वैव सुधामिमाम्। एवं विनिमये जाते सुधाराज्ञा प्रपीयतां प्रापश्यामो वयं सर्वे श्रीमद्भागवतामृतं। क्वा सुधा क्वा कथा लोके क्वा काचा क्वा मलर्महान्। ब्रह्मरातो विचार्येवं तदा देवाञ्चः सः अभक्तांस्ताश्च विज्ञाया नाददौ च कथामृतं। श्रीमद्भागवती वार्ता सुराणामपि दुर्लभा। राज्ञो मोक्षं तथा वीक्ष्य पुराधातापि विस्मृता सत्यलोके तुलां वदद्वा। तोलयत् साधनान्यजः लघुन्यानि जातानि गौरवेण इदं महत्। तथा ऋषिगणाः सर्वे विस्मयं परमं ययुः। मेनिरे भगवद्रूपं शास्त्रं भागवतं कलौ। पठनाच्छ्रावणात्साद्यो वैकुण्ठफलदायकं। सप्ताहेन श्रुतं चेतत् सर्वथा मुक्तिदायकं। सनकाद्यै पुरा प्रोक्तं नारदाय दयापर यद्यपि ब्रह्मसम्बन्धः श्रुतमेतत् सुरार्दर्शनः। सप्ताहश्रवणाभ्युदये कुमारेस्तस्य भासितः। शौनक उवाच। लोकविग्रहमुक्तस्य नारदस्यास्त्रस्य च विधिश्रवे कुतः प्रीतिसंयोगः कुत्र देशः। सूत उवाच। अत्र ते कीर्तयिष्यामि भक्तियुक्तं कथानकं। सुखेन मम यत्प्रोक्तं रहस्यं विचार्य च। एकदा हि विशालायां चत्वारः ऋषयो मलाः सत्सङ्गार्थं यत्समायाता दादर्शुस्तत्र नारदं। कुमारः ऊचुः कथं ब्रह्मन्नदीनमुखः कुतश्चिन्तातुरो भवान्। त्वरितं गम्यते कुत्र कुतश्चागमनं तव। इदानीं शून्यचित्तोऽसि गतवित्तो यथा जनाः तवेदं मुक्तसङ्गस्य नोचितं वदकारणम्। नारद उवाच। अहं तु पृथिवीं यातो ज्ञात्वा सर्वोत्तमामिति। पुष्करं च प्रयागं च काशीं गोदावरीं तथा हरिक्षेत्रं कुरुक्षेत्रं श्रीरङ्गं सेतुबन्धनम्। एवमादिषु तीर्थेषु भ्रममाण इतस्ततः न पश्यं कुत्रचिच्छर्ममनासन्तोषकारकं। कलिनाधर्ममित्रेण धैर्यं बाधिताधुना। सत्यं नास्ति तपः शौचं दयादानं न विद्यते। उदरं भरिणो जीवा वराकाकूटभाषिणः। मन्दः सुमन्दमतयो मन्दभाग्या हृद्रुताः। पाखण्डनिरताः सन्तो विरक्ताः सपरिग्रहाः। तरुणी प्रभुता गेहे श्यालुको बुद्धिदायकः। कन्या विक्रयणो लोभा दम्पतीनां च कल्कनम्। आश्रमायवनैरुद्धास्तीर्थानि सरितस्तथा। देवतायतनान्यत्र दुष्टैर्नष्टानि भूरिशाः। न योगिनैव सिद्धो वा न ज्ञानी सतक्रियो नराः। कलिदावानलेनाद्या साधनं भस्मतां गतम्। अट्टशूला जनपदाः शवशूला द्विजातयः। कामिन्यः केशशूलिन्यः सम्भवन्ति कलाभ्यः। एवं पश्यन् कलेर्दोष्टान् पर्यटन्नमनीमहं। यामुनं तन्नवापन्नो यत्र लीला हरेरभूत् तत्राश्चर्यं मया दृष्टं। सूर्यतां तन्मुनीश्वरः। एका तु तरुणी तत्र निखणा खिन्नमानसा।
वृद्धो दोपतितो पार्श्वे निःश्वासान्तावचेतनौ शुश्रूषन्ति प्रबोधन्ति रोदिते च तयो पुराः दशदिक्षु निरीक्षन्ति रक्षितारं निजं वपुः विज्यमाना शतस्त्रे विरबोध्यामाना मुहुर्मुहुः दृष्ट्वा दूराद् गतः सोऽहं कौतुकेन तदन्तिकं मां दृष्ट्वा चोदितावाः विह्वला च ब्रवीद्विजाः बालोवाच भो भो साधु क्षणं तिष्ठमचिन्तामपि नाशया दर्शनं तव लोकस्य सर्वथा हरं परं बहुधा तव वाक्येन दुःखशान्तिर्भविष्यति यदा भाग्यं भवेत् भूरि भवतो दर्शनं तदा नारद उवाच काशी त्वं का विमौ चेमा नार्या का पद्मलोचनाः वद देवी सविस्तारं स्वस्य दुःखस्य कारणं बालोवाच अहं भक्तिरिति ख्याता इमौ मे तनयो मतौ ज्ञानवैराग्यनामानौ कालयोगेन जर्जरौ गङ्गाद्या सरितश्चेमा मत्सेवार्थं समागताः तथापि न च मे श्रेया सेविताया सुरैरपि इदानीं शृणु मद्वार्तां साचेतस्त्वं तपोधना वार्ता मे वितता पश्यति तां श्रुत्वा सुकुमावः उत्पन्ना द्रविडेशाहं वृद्ध्यं कर्णाटके गता क्वचिन्महाराष्ट्रे गुर्जरे जीर्णितां गताः तत्र घोरकलेर्योगात् पाखण्डैखण्डिताङ्गकाः दुर्बलाहं चिरं याता पुत्राभ्यां सामन्दतां वृन्दावनं पुनः प्राप्य नवीने वासरूपिणी जाताहं युवती सम्यक् प्रेष्ठरूपा तु साम्प्रतम् इमौ तु सहितावत्रा सुतो मे क्लेशताश्रमात् इदं स्थानं परित्यज्य विदेशं गम्यते मया जरठत्वं समायातौ तेन दुःखेन दुःखिता साहं तु तरुणो कस्मात् सुतौ वृद्धा विमौ कुताः त्रयाणां सा चरित्वा द्वै परित्यां कुत्रश्चितं घटते जरठा माता तरणौ तनयाविति अतः शोचामि चात्मानं विस्मयाविष्टमानसा वद योगनिधे धीमन् कारणं चात्र किं भवेत् नारद उवाच ज्ञानेनात्मनि पश्यामि सर्वमेतत्त्वावानघे न विषादस्त्वया कार्यो हरीशं ते करिष्यति सूत उवाच क्षणमात्रेण तज्ज्ञात्वा वाक्यमुचे मुनीश्वरः नारद उवाच शृणुष्व बहितावारे योगोऽयं दारुणः कलिः तेन लिप्ताः सदाचारो योगमार्गस्तपांसि च जना अघासुरायन्ते साठ्यदुष्कर्मकारिणः यः सन्तो विषीदन्ति प्रहसन्ति ह्रसादवः दत्ते धैर्यं तु यो धीमान् सा धीरः पण्डितोऽथवा अस्पृश्यानवलोक्येयं शेषभारकरीधरा वर्षे वर्षे क्रमज्जाता मङ्गलं नापि दृश्यते न त्वामपि सुते साकं कोऽपि पश्यति साम्प्रतम् उपेक्षितानुरागन्धेर्जर्जरत्वेन संचिता वृन्दावनस्य संयोगात् पुनस्त्वं तरुणी न वा धन्यं वृन्दावनं तेन भक्ति नृत्यते यत्र च अत्रे मोग्राहका भावान्न जरामपि मुञ्चिताः किञ्चिदात्मसुखेनेह प्रासुप्तिर्मन्यते नौ भक्तिरुवाचो कथं पारीक्षिताराज्य स्थापितुराशुचीकली प्रावृत्ते तु कलौ सर्वसारा कुत्र गतो महान् करुणापुरेण हरिणाप्या धर्मा कथमीक्षते इमं मे संशयं छिन्दे त्वाद्वाचा सुखितास्म्यहं नारद उवाच यदि पृष्टस्त्वया बाले प्रेमता श्रवणं कुरु सर्वं वक्ष्यामि ते भद्रे कस्मलं ते गमिष्यति यदा मुकुन्दो भगवान् समां त्यागत्वा स्वापदं गतं तद्विज्ञाप्ति कलीरायाता सर्वसाधनबाधकाः दृष्टो दिग्विजयराज्ञा दीनवत्सरणं गताः न मया मारिणेयोऽयं सारङ्गः इव सारभोग्यत्फलं नास्ति तपसा न योगेन समाधिनाः तत्फलं लभते सम्यक् करौके शवकीर्तिना एकाकरं कलिं दृष्ट्वा सारवत्सारनीरसं विष्णुराता स्थापितवान् कलिजानां सुखाय च कुकर्माचरणात् सारः सर्वतो निर्गतोऽधुना पदार्था संचिता भूमौ बीजहीनास्तुषा यथा विप्रेर्भागवती वार्ता गेहे गेहे जने जने कारिता कणलोभेन तथा सारस्ततो गताः अत्युग्रभूरिकर्माणो नास्ति कारोरवाचनः तेऽपि तिष्ठन्ति तीर्थेषु तीर्थसारस्ततो गताः कामक्रोधमहालोभा तृष्णाव्याकुलचेतसाः तेऽपि तिष्ठन्ति तपसि तपासारस्ततो गताः मनसाश्चायल्लोभात् पाखण्डसंश्रयात् शस्त्रानभ्यसनात् चैव ध्यानयोगफलं लभत् पण्डितास्तु कलत्रेण रमन्त्रे महिषा इव
पुत्रस्योत्पादने दक्षा आदक्षा मुक्तिसाधने न हि वैष्णवता पुत्रा सम्प्रदया पुरासराः एवं प्रलयतां प्राप्तो वस्तुसारा स्थले स्थले अयं तु युगधर्मो हि वर्तते कस्य दूषणम् अतस्तु पुण्डरीकाक्षा सहते निकटे स्थिताः सूत उवाच इति तद्वचनं श्रुत्वा विस्मयं परमं गता भक्तिरुचे वचो भूया सुहृतं तच्च शौनकः भक्तिरुवाच सुरसे त्वं हि धन्योऽसि मद्भाग्येन समागताः साधूनां दर्शनं लोके सर्वसिद्धिकरं परं जयति जयति मायां यस्य कायाधवस्ते वचनरचनमेकं केवलं चाकल्या द्रवपदमपि यातो यत्कृपातो द्रवोऽयं सकलकुशलपात्रं ब्रह्मपुत्रं नतास्मि।